श्रीविष्णुरूपाय नमः शिवाय। साईनाथाष्टकम्। पत्रिग्राम समुद्भूतं द्वारकामायिवासिनं भक्ताभीष्टप्रदं देवं साईनाथं नमाम्यहं। महोन्नतकुले जातं क्षीराम्बुधि समे शुभे द्विजराजं तमोज्ञं तं साईनाथं नमाम्यहं। जगदुद्धारणार्थं यो नररूपधरो विभुः योगिनं च महात्मानं साईनाथं नमाम्यहं। साक्षात्कारे जये लाभे स्वात्मा रामो गुरोर्मुखात् निर्मलं मम गात्रं च साईनाथं नमाम्यहं। यस्य दर्शनमात्रेण नश्यन्ति व्याधिकोटयः सर्वे पापः प्रणश्यन्ति साईनाथं नमाम्यहं। नरसिंहादिशिष्याणां ददौ योऽनुग्रहं गुरुः भवबन्धापहर्तारं साईनाथं नमाम्यहं। धनाढ्यान् च दरिद्राण्यः समदृष्ट्येव पश्यति करुणासागरं देवं साईनाथं नमाम्यहं। समाधिस्थोऽपि यो भक्त्या समतीर्थार्थदानतः अचिन्त्य महिमानन्तं साईनाथं नमाम्यहम् इति శ్రీ సాయినాథాష్టకం సంపూర్ణం. మరిన్ని స్తోత్రాల కోసం ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.